हरि ओं श्रीगुरुभ्यो नमः। श्रीसीतालक्ष्मणभरतशत्रुघ्नहनुमत्समेत श्रीरामचन्द्रस्वामिने नमो नमः। श्रीमद्वाल्मीकिरामायणं सुन्दरकाण्डं सप्तमसर्गः। पुष्पकविमानदर्शनं। सवेश्मजालं बलवान् ददर्श व्यासक्तवैडूर्यसुवर्णजालं यथा महत्प्रावृषिमेघजालं विद्युत्पिनद्धं सविहङ्गजालं निवेशनानं विविधाश्च शालाः प्रधानशङ्खायुधचापशालाः मनोहरश्चापि पुनर्विशालाः ददर्श वेश्मादृशु चन्द्रशालाः गृहाणि नानावसुराजितानि देवासुरैश्चापि सुपूजितानि सर्वैश्च दोषैः परिवर्जितानि कविर्ददर्श स्वबलार्जितानि तानि प्रयत्नेन समाहितानि मयेन साक्षादिव निर्मितानि महीतले सर्वगुणोत्तराणि ददर्श लङ्काधिपतेर्गृहाणि ततो ददर्शोच्छ्रितमेघरूपं मनोहरं काञ्चनचारुरूपं रक्षोदिपस्यात्मबलानुरूपं गृहोत्तमं ह्यप्रतिरूपरूपम् महीतले स्वर्गमिवावतीर्णं श्रियाज्वलन्दं बहुरत्नकीर्णं नानातरूणं कुसुमावकीर्णं गिरेरिवाग्रं रजसावकीर्णं नारीप्रवेगैरभिदीप्यमानं तडिद्भिरम्बोद् अवदर्च्यमानं हंसप्रवेगैरिव वाह्यमानं श्रियायुधं खे सुहृदं विमानं यथा नगाग्रं बहुधातु चित्रं यथा नभश्चग्रहश्चन्द्रचित्रं ददर्शयुक्तीकृतमेघचित्रं विमानरत्नं बहुरत्नचित्रं महीकृता पर्वतराजिपूर्णाः शैलाकृता वृक्षविधानपूर्णाः वृक्षाकृता पुष्पविधानपूर्णाः पुष्पं कृतं केसरपत्रपूर्णम् कृतानि वेश्मानि च पाण्डुराणि तथा सुषुप्तान्यपि पुष्कराणि पुनश्च पद्मानि सकेसराणि धन्यानि चित्राणि तथा वनानि पुष्पाहुयं नाम विराजमानं रत्नप्रभाभिश्च विवर्धमानं वेश्मोत्तमानामपि चोच्यमानं महाकविस्तत्र महाविमानं कृताश्च वैडूर्यमया विहङ्गाः रूप्यप्रवाळैश्च तथा विहङ्गाः चित्राश्च नानावसुभिर्भुजङ्गाः जात्यानुरूपा तुरगा शुभाङ्गाः प्रवाळजाम्बूनद पुष्पपक्षाः सलीलमावर्जित जिह्मभक्षाः कामस्य साक्षादिव भान्तिपक्षाः कृता विहङ्गा सुमुखा सुभक्षाः नियुज्यमानास्तु गजासु हस्ताः सकेसराश्चोत्परपत्रहस्ताः बभूव देवी च कृतासु हस्ताः लक्ष्मीस्तदा पद्मिनी पद्महस्ताः इतीव तद्गृहमभिगम्य शोभनं सविस्मयो नगमिव चारुशोभनं पुनश्च तत्परमसुगन्धिसन्दरं हिमाद्ये नगमिव चारुगन्धरं ततः सदां कविरभिपद्य पूजितां चरन्पुरीं दशमुखबाहुपालिताम् अदृश्यतां जनकसुधां सुपूजितां सुदुःखितपरिगुणवेगनिर्जितां ततस्तदा बहुविधभाविदात्मनः कृतात्मनो जनकसुधं सुवर्त्मनः अपश्यतो भवदधिदुःखितं मनः सुचक्षुष प्रविचरतो महात्मनः। इति श्रीमद्रामायणे सुन्दरकाण्डे सप्तमः सर्गः। हरे राम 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 हरे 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 कृष्ण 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 हरे हरे। सर्वं श्रीकृष्णार्पणमस्तु। ओं श्रीमहाविष्णुवे नमो नमः।